श्रीमत्यै गोदायै नमः श्रीमते रामानुजाय नमः श्रीमते निगमान्त महादेशिकाय नमः श्रीमते श्रीरंगरामानुज महादेशिकाय नमः श्रीमते श्रीवराह महादेशिकाय नमः श्रीमते श्रीपद्मनाभगुरवे नमः श्रीमते श्रीमुकुन्दगुरवे नमः गुरुभ्यस्तद्गुरुभ्यश्च नमो वाकमधीमहे वृणीमहे च तत्राद्यौ दम्पती जगतां पति अस्मद्गुरुपरम्पराये नमः श्रीविष्णुचित्तकुलनन्दनकल्पवल्ली श्रीरङ्गराजहरिचन्दनयोगदृश्यां साक्षात् क्षमां करुणया कमलामिवान्याम् गोदामनन्यशरणशरणं प्रपद्ये नमः सभायै अस्माकं उपन्यासस्य कृते अनन्यशरणः अयं जनः गोदामेव शरणं याति यतोहि वाचं प्रसन्न मधुरां मम संविधेहि इति आचार्याः प्रार्थयन्ते कैमुतकन्यायेन वयं किं वदाम अत एव गोदायाः कृपया एव अयं च उपन्यासः प्रचलति सा एव चालयति अद्यतन पद्यं भवति एल्ले इलंगिलिये एल्ले इलंगिलिये इति पंचदश पद्यम् एषैव गोपकन्यानां प्रबोधनस्य कृते अंतिम पद्यम् एतदनन्तरं गोपकन्याः सर्वेपि सर्वाः अपि नन्दगोपस्य गृहं प्रति गमिष्यन्ति अस्मिन् पद्ये अथवा अनेन पद्येन सा कन्या प्रबोध्यते या श्रीवैष्णवसङ्गेषु बहु औत्सुक्येन भागं स्वीकरोति उत्सुका भवति यथा इति चेत् कथम् इति चेत् वदन्ति शटकोप महामुनयः पेरुं पुलवु आनिरे कानिल् पिरान् उलनेन्र पिन्सेल्लुम् भगवतः स्मृतिः यावती वर्तते तैः यदि गवां गोष्ठी बह्वयः गवाः यदि एकत्र गच्छन्ति चेत् अहो कृष्णः अपि अत्रैव अस्ति अत्रैव स्यात् इति कृष्णस्य अन्वेषणं कुर्वन्ति कृष्णमेघाः दृश्यन्ते चेत् अहो कृष्णस्य वर्णः इति एव तेषां चिन्तनम् आसीत् तद्वत् एषा गोपकन्यापि श्रीवैष्णवाः यदि मार्गे आगच्छेयुः तर्हि उत्साहेन तेषां वन्दनादिकं करोति किन्तु इदानीं शयनं कुर्वती अस्ति यतोहि निद्रा बलवती निद्रा तावत् बलवती अस्ति सर्वेषामपि
निद्रायाः प्रभावः एषापि इदानीं शेते अपि च वाचालिका एषा कन्या या शेते अन्तः सम्यक् भाषते सर्वेषामपि प्रीतिर्जायते अनया यदा सा भाषणं करोति यदा सा भाषते पद्यम् एवं भवति इल्ले इलंगिलिये इन्नमुरंगुदियो सिल्लन्रगेन्मिन् नंगैमीर् போதர்கின்றேன் வல்லே உன்கத்துறைகள் பண்டே உன்வாயெரிதும் வல்லீர்கள் நீங்களே நானேதான் ஆயிடுக உள்ளே நீ போதாய் உனக்கென்ன வேருடையை எல்லாரும் போந்தாரோ போந்தார் போந்தெண்ணிக்கொள் வல்லானை கொன்றானே மாற்றாரை மாற்றை கவல்லானே மாயனை பாடேலோரும்பாவாய் எல்லை இளங்கிளியே இன்னம் உறங்குதியோ சில்லன் ரகையன்மின் நங்கைமீர் போதர்கின்றேன் வல்லை உன் கட்டுரைகள் பண்டே உன் வாயறிதும் வல்லீர்கள் நீங்களே நானேதான் ஆயிடுக ஒல்லை நீ போதாய் உனக்கென்ன வேறுடையை எல்லாரும் போந்தாரோ போந்தார் போந்தெண்ணிக்கொள் வல்லானை குன்றானை மாற்றாரை மாற்றைக்க வல்லானே மாயனை பாடேரோ என்பாவாய் बहु स्वारस्यं वर्तते सम्भाषणरूपेण इदं च पद्यं भवति या गोपकन्याः याः गोपकन्याः बहिरागताः तेषां वाक्यं प्रथमं जातम् इल्ले इलंगिलिये इन्नम उरंगुदियो तच्छ्रुत्वा अंतस्सति यस्याः प्रबोधनम् इदानीं कर्तव्यं सा वदति छिल्लन् रगेन्मिन् नंगेमीर् போதர்கின்றேன் तर्हि प्रत्युत्तरं तस्य वल्ले उन् कट्टुरैहल् पण्डे उन् वायरिदं ताः वदन्ति ஏஷா வதத்தி வல்லீர்கள் நீங்களே நானேதான் ஆயிடுக அனந்தரம் பகிஹி ஒல்லை நீ போதாய் உனக்கென்ன வேருடையை அதுவா வேருடைமை பாட்டத்வயம் வர்த்தது அந்த எல்லாரும் போந்தாரோ பகிஹி போந்தார் போந்தெண்ணிக்குள் அனந்தரம் பத்யச சமாபனம் பவதி மாயனை பாடேலோ இது எல்லே எல்லே இது வினோதார்த்தம் சகீனாம் மத்தியே பிரயுக்தமான சப்தஹ பிரயுஜ்யமான சப்தஹ பிரயுஜ்யமான சப்தஹ எல்லே இது परिहास वाक् परिहासवाचमिति अवगन्तुं शक्यते आश्चर्य गर्भितं तत् इल्ले यतोहि ह्यः एव सा एवम् उक्तवती अहं तत्र प्रथमम् आगमिष्यामि इत्यादिकम् उक्त्वा इदानीं सा शेते அத்தையவ எல்லே இளங்கிளியே கிளி சுகவத் சோபா அஸ்யாஹ அபி இளங்கிளி டிம்ப இத்யுச்சதே ஓ மிருகாணாம் அதவா பக்ஷீனாம் யதா தேஷாம் பிரசவஹ பவதி ये जाताः तान् ताः डिम्बशब्देन उच्यन्ते
इलङ्गिळि इत्युक्ते बहु शोभा वर्तते, रमणीया अस्य अस्य वाणी अस्याः वाणी इत्यादिकम्। इन्नम् उरङ्गदियो, किम् एतावत् पर्यन्तं शयमाना वर्तते, शयाना वर्तते। यत् न साधु न युक्तम् एतत्, एतावत् पर्यन्तं त्वं शेषे शय्यातः उत्तिष्ठ, गच्छ इदानीम् अस्माभिः सह इति भावः। इन्नम् उरङ्गदियो, सज्जी भवितव्यं खलु, पूर्वमेव उक्तवन्तः उक्तवत्यः वयं पञ्चवादने वा सा अथवा यदा प्रभातवेला जायते तदा वयम् आगमिष्यामः इति उक्तवत्यः खलु। इन्नम् उरङ्गदियो, तर्हि इलङ्गिळि या अन्तः तिष्ठति सा वदति छिल्लन् रगयेन्मिन्, छिल् छिल्लन् रगयेन्मिन्, शब्दं मा कार्षीः इति उच्यते खलु। किमर्थम् ईदृशः शब्दः क्रियते युष्माभिः? अत्र श्रिल् इति आङ्ग्लभाषायामपि शब्दः अस्ति श्रिल्, तस्यापि अर्थः एषः एव। कठोरशब्दः इतिवत् छिल्लन् रगयेन्मिन्, अहं शये, अहम् इदानीं शय्यायां वर्ते, निद्रा अपि न त्यक्ता मया। किमर्थम् एवं शब्दः क्रियते युष्माभिः? छिल्लन् रगयेन्मिन्, तूष्णीं भवन्तु, तूष्णीं भवत, नङ्गमीर् ओदर्गिन्रेन्, नङ्गमीर् इति परिहासार्थं सा वदति। वयमपि कदापि बालान् अथवा बालिकाः दृष्ट्वा भवन्तः आगच्छन्तु, भवत्यः आगच्छन्तु इति हास्यार्थं विनोदार्थं वदामः खलु, तद्वत् नङ्गमीर् इति बहुवचने मर्यादरूपेण सा इदानीं वदति नङ्गमीर्। प्रियमहिलाः इति पोदर्गिन्रेन्, आगच्छामि आगच्छामि। लोके चतुराः जनाः बहवः वर्तन्ते, तेभ्यः यदि किमपि कार्यं दीयते एवं कुरु इति उच्यते चेत् अवश्यं करोमि। पञ्चनिमेषाः दीयन्ताम् इदानीमेव आगत्य तत् करोमि इति उक्त्वा कुत्रापि पलायन्ते, पुनः नैव आगच्छन्ति। वयं तु प्रतीक्षां कृत्वा तत्रैव स्थास्यामः, तथापि तथापि ते नैव आगमिष्यन्ति तत् तस्य कार्यस्य कृते, नैव निराकुर्वन्ति, न करिष्यामि इति न वदन्ति, किन्तु अवश्यं करोमि अवश्यं। पञ्चनिमेषाः प्रदीयन्तं, कुत्रापि गन्तव्यं, गत्वा आगमिष्यामि इत्युक्त्वा पलायन्ति। तद्वत् पोदर्गिन्रेन्, तिष्ठ तिष्ठ इदानीम् आगच्छामि। अस्माकं गृहेपि पुत्राः पुत्र्यः वर्तन्ते खलु, प्रातःकाले यदि तां प्रबोधयामश्चेत् किं वदन्ति? पञ्चनिमेषाः दीयन्ताम्, अहमेव उत्थाय आगमिष्यामि इत्युक्त्वा सम्यक्
निद्रां कुर्वन्ति। तद्वत् सापि वदति ओदर्गिन्रेन् तर्हि अहेहे पादम् अहिरेव जानाति इति हि वचनं श्रीमद् रामायणेपि एतत् वचनं भवति वाल्मीकि महर्षिभिः प्रयुक्तं भवति युद्धकाण्डे इति एवं मन्ये सुन्दरकाण्डे वा युद्धकाण्डे वा। तर्हि ताः कन्याः जानन्ति वल्लेवुन् कट्टुरेगल् पण्डेवुन् वायरिदम् त्वं चतुरा इति वयं जानीमः तव वाक्चातुर्यमपि अस्माभिः ज्ञातम्। त्वमेव उक्तवती खलु ह्यः अहमागत्य सर्वं करिष्यामि इति वयं जानीमः। वल्लै उन् कट्टुरेगल् पण्डे उन् वायरितं कट्टुरेगल् वचनानि यावति चतुरा इति चेत् यदि दोषः त्वय्येव स्यात् तथापि अस्मासु आरोपयितुं शक्तं त्वया வல்லீர்கள் நீங்களே நானே தான் ஆயிடுக தரிஹி சா வதத்தி நைவ நைவ அஹம் ந பலவதி யூயமேவ பலவத்யஹ ந சக்யம் மயா யுஷ்மான் ஜேதும் அபிச்ச தோஷஹ மையேவ ஸ்யாத் நானே தான் ஆயிடுக தோஷஹ மமைவ ஸ்யாத் அத்ர श्रीवैष्णवानां लक्षणम् उच्यते। श्रीवैष्णवाः कथं लोकेन सह अथवा श्रीवैष्णवैः सह लोकेन सह इत्युच्यते चेत् दोषः क्लेशः भवति। श्रीवैष्णवैः सह कथं व्यवहारः कर्तव्यः अहमेव दुष्टः दोषः ममैव भवान् क्षमतु इति क्षमां करोतु इति क्षमताम् इति श्रीवैष्णवाः एवं वदेयुः। तत् सूचयितुमेव नानेदान् आयुडग इत्यपि प्रयुक्तं गोदादेव्या वल्लीर्गल् नीङ्गले नानेदान् आयुडग दोषः ममैव स्यात् अहमेव आगच्छामि समयः दीयताम् इति अत्र पूर्वमेव उक्तं खलु यश्च कश्चापि अवकाशः सन्दर्भः तत्र प्राप्यते इतिहासपुराणानां स्मृतीनामेव स्मृतिर्जायते भागवतानां। श्रीमद् रामायणे कैकेय्याः वचनं श्रुत्वा राजा दशरथः रामं वनं प्रेषयति। रामलक्ष्मणयोः विवादः सञ्जातः। कः कारणं भवति? लक्ष्मणः बहुकुपितः। स वदति सर्वेपि दण्डनीयाः। एवं वदति लक्ष्मणे श्रीरामः प्रतिवचनं ददाति एषः मम दोष एव मम कर्म एव इत्यपि वचनमस्ति। बहु स्वारस्यं तत्र रामलक्ष्मणयोः विवादः संवादः एष तत्र यः विद्यते बहु स्वारस्यं वर्तते तत्र। न मन्थराय न च मातुरस्य दोषो न राज्ञो न च राघवस्य मत्पापमेवात्र निमित्तमासीत् वनप्रवेशे रघुनन्दनस्य। मन्थराजाः अपि दोषः न, मातुः कैकेय्याः कैकेय्याः अपि न,
नापि राज्ञः दशरथस्य राघवः सर्वेपि राघवः दशरथः अपि राघवः रामोपि राघवः लक्ष्मणोपि राघवः मत्पापमेवात्र निमित्तमासीत् लक्ष्मण मत्पापं किमपि आसीत् तदेव निमित्तम् अभवत् वनं प्रति गमने इति कः वदति भगवानेव अवतारं स्वीकृत्य मानुषरूपेण वदति प्रातः स्मरणीयः विषयः श्रीवैष्णवाः दोषारोपणं स्वेषु एव कुर्वन्तु इति ஒல்லைனே போதாய் உனக்கென்ன வேருடையை தர்ஹி பாலிகாஹ கன்யாஹ கோபகன்யாஹ வதந்தி அஸ்து சா யதா பிருச்சதி கிம் கர்த்தவ்யம் மயா தர்ஹி ஏதாஹ வதந்தி ஒல்லைனே போதாய் உனக்கென்ன வேருடையை கிம் சிந்தயந்தி வர்த்தசே किमपि रहस्येन करोमि इति वा पृथक्तया किमपि करोमि इति त्वं चिन्तयसि वा मैवं मा एवम् उनक्किन्न वेरुडै किमर्थम् अन्यं पन्थानं प्रति त्वं गन्तुम् इच्छसि आगच्छ अस्माभिः सह तर्हि सा चतुरा खलु तस्याः अपि इदानीं निद्रा इतोपि किञ्चित् कर्तव्या सा पृच्छति एल्लारं पोन्दारो सर्वा अपि कन्याः आगताः किम् एल्लारं पोन्दारो यदि कापि न आगतवती तर्हि तस्याः प्रबोधनं प्रथमं भवेत् अनन्तरं झटिति एव अहम् आगमिष्यामि इति भावः आम् आम् सर्वाः अत्र आगताः त्वमेव बहिरागत्य गणनां कुरु पोन्दार् पोन्देण्णिकोल् प्रथमम् अत्र आगच्छ बहिरागच्छ पश्य वयं सर्वाः अपि अत्र आगताः त्वमेव गणनां कुरु पोन्दार् पोन्दन्निकुल् तर्हि सा प्रसीदति अस्तु आगच्छामि किं वा कर्तव्यं मया इत्युच्यते चेत् वल्लानै कुण्ड्रानै मात्रारे मात्रैकवल्लानै मायनै पाडेरो रम्भावाय् कंसेन प्रेषिताः कुवलयापीठ इत्यादयः दुर्जनाः वैरिणः कृष्णेन हताः वल्लानै कुण्ड्रानै मात्रारै मात्रैकवल्लानै भगवतः करुणा एवं वर्तते आदौ एव सः वैरिणं न मारयति तस्य अवकाशं ददाति यदि आत्मनः परिवर्तनं कृत्वा सः साधुर्भूत्वा आगच्छति चेत् क्षाम्यति भगवान् यदि तन्न भवति तर्हि मारयति रावणस्यापि एवमेव जातं सम्यक् अत्र चिन्तयामश्चेत् वयमेव वैरिणः भगवतः स्वतन्त्राः वयम् इति मत्वा एव सर्वं कार्यं कृतं सर्वं कर्म सम्पादितम् अहो करुणा एवं वर्तते दया एवं वर्तते अस्मासु वैरता या आसीत् तामेव मारितवान् भगवान् इदानीं वयं दासभूताः खलु किङ्कराः खलु
अस्मासु या वैरता आसीत् ताम निहत्य अस्मानपि स्वीकृतवान् खलु मायनै अतएव मायनै मायन शब्दस्य पूर्वमेव उक्तं बहु व्याख्यानं कृतं आश्चर्य शक्तिमान् भगवान् अस्मानपि परिवर्तितवान् खलु मायनै पाडेरो रम्भावाय तस्य नाम संकीर्तनं कुर्मः तस्य चिन्तनं कुर्मः तस्यैव स्तुतिं गायाम इति भावः पाडेरो रम्भावाय इति अत्र स्वापदेशे नानेदा नायडग इति प्रतिदिनं स्मरणीयं यदि विवादः भवति यदि वादविवादौ भवति श्रीवैष्णवेषु तर्हि झटिति एव श्रीवैष्णवैः एवं वयं वक्तव्यं दोषः ममैव क्षम्यताम् इति परस्परं भावयन्तः एवमेव वर्तितव्यम् स्वारस्यं वर्तते अत्र ऐतिह्ये ओल्लैनी पोदाय् अत्र उनक्केन्न वेरुडयै त्वं नूतनं पन्थानं स्वीकर्तुं न अर्हसि यः पन्थाः अस्माकं सर्वेषां कृते वर्तते तस्मिन्नेव त्वयापि गन्तव्यम् इति भावः कुरताळ्वान् श्रीवत्साङ्कमिश्राः रामानुजाचार्यस्य श्रीभाष्यकारस्य श्रीभाष्यकाराणां प्रधानः शिष्याः आसन् यदा चोळराजस्य सभायां तेषां दृष्टिर्निष्कासित तेषां नयने निष्कासिते ते पुनः श्रीरङ्गं प्रति आगतवन्तः किन्तु असूयया ईर्ष्यया स च राजा श्रीरङ्गे रामानुजाचार्याः वा तत्सम्बन्धिनः वा प्रवेष्टुं नैव अर्हन्ति तान् अन्तः तेषां कृते अनुमतिर्न दातव्या इति उक्तवान् तदा आयुवान् एतं विषयं न ज्ञातवन्तः यदा ते द्वारं प्रति गतवन्तः प्रथमं निराकृताः आसन् अनन्तरं आरक्षकेषु कोऽपि उक्तवान् एतं वयं अनुमन्यामहे यतोहि आत्मगुणपरिपूर्णः कुरतैवान् आत्मगुणपरिपूर्णः अत एव केवलं तमेव प्रवेशयामः इति तर्हि अयवान् सर्वं ज्ञात्वा एवम् उक्तवन्तः रामानुजसम्बन्धेन यदि अहम् अन्तः प्रवेष्टुम् अर्हामि तर्हि अहम् आगमिष्यामि तर्हि अहम् अन्तः गच्छामि रामानुजसम्बन्धं त्यक्त्वा स्वस्यैव किमपि हेतोः यदि मम अनुमतिर्दीयते तन्नैव रोचते मे मह्यम् अहं तिरुमालिनं सोले प्रति गच्छामि इति रामानुजसम्बन्धः एव मह्यं रोचते इति उक्तवन्तः कुरतावान् महाभागाः महाचार्याः आचार्यश्रेष्ठाः यतोहि ओल्लैनी पोदाय् उनक्केन्न वेरुडयै अस्माभिः एकस्वादनभुञ्जीत इद्वत् सङ्गोष्ठ्या सह वर्तितव्यम् अस्माभिः गोष्ठीं सङ्गोष्ठीं विहाय त्यक्त्वा रहस्येन न किमपि एकाकी भूत्वा एकाकिनी भूत्वा किमपि कर्तव्यम् इति भावः
एतेन अद्यतन उपन्यासः समापितः। श्रीमत्यै योदायै नमः। श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः।